भविष्यपुराणम् उत्तरपर्व अष्टचत्वारिंशदधिकशततमोऽध्यायः। कन्याप्रदानमाहात्म्यवर्णनम्। श्रीकृष्णोवाच ब्रह्मदेयां तु यः कन्याम् अलङ्कृत्य प्रयच्छति सप्तपूर्वान् भविष्यांश्च स्वकुले सप्तमानवान् तेन कन्या प्रदानेन सत्तारयत्य संशयम् लोकानाप्नोति च तथा दक्षस्यैव प्रजापतेः प्राजापत्येन विधिना आत्मानं च समुद्धरेत् महत्पुण्यमवाप्नोति स्वर्गलोकं च गच्छति। भोगवाश्वप्रदानानि गजदानं तथैव च दत्त्वा तु वर्णहीनाय घोरे तमसि मज्जति। बहुवर्षसहस्राणि पुरुषं काकमश्नुते शुल्केन दत्त्वा कन्यां च घोरं नरकमाप्नुयात्। बहून्यब्दसहस्राणि तथा अशुचे भुङ्नरः स्वर्णां च सवर्णेभ्यो दद्यात् कन्यां यथाविधि। दत्त्वा चाधिकवर्णाय द्विगुणं निर्गुणं तथा द्विजपुत्रमनाथं वा संस्कुर्यात् यश्च कर्मभिः चोडोपनयाद्यैश्च सोऽश्वमेधफलं लभेत्। अनाथां कन्यकां दत्त्वा नाकलोके महीयते। कन्यया सह दत्तं च सुवर्णं वह्निमूलकं सकलं द्विगुणं तस्य फलमुक्तं पुरातनैः। कन्यादानादवाप्नोति दक्षलोकं नरोत्तम विष्णुपूजा समं पुण्यं तत्कन्यापूजया भवेत्। विमानमाहृत्य मनोभिरामं सुराङ्गनागीतविलासहृद्यं प्राप्नोति लोकं त्रिदशोत्तमानां कन्याप्रदानान्न विचारणेति। कन्याप्रदानान्न विचारणेति इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे कन्याप्रदानवर्णनं नामाष्टचत्वारिंशदुत्तरशततमोऽध्यायः।